सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। वसुधैव कुटुम्बकं। पूर्वं सन्त तुकारामः आसीत्। तस्य जीवनस्य घटना एषा। सः पुण्यपत्तनसमीपे देहु नामके ग्रामे निवसति स्म। सः प्रातः उत्थाय स्नानादिकं समाप्य भोजनादि चिन्ताम् अकृत्वा वीणां करतालं च गृहीत्वा निर्जनं पर्वतं गच्छति स्म भजनं कर्तुं। कदाचित् तत्र गतः सः कानिचित् दिनानि गृहं न प्रत्यागच्छति स्म अपि। गृहे भोजनार्थं किमपि अस्ति वा न वा इति तु कदापि न पश्यति स्म। कदाचित् भार्यायाः आवल्याः बन्धूनां ग्रामजनानां च अनुरोधं पुरस्कृत्य तुकारामवर्यः चटकादिभ्यः कस्यचित् क्षेत्रस्य परिरक्षणम् अङ्गीकृतवान्। अनन्तरदिने प्रातः एव सः क्षेत्ररक्षणार्थं गतवान्। तत्र गतेन तेन पक्षिणः नैव निवारिताः, परम् आनन्देन भजनं कृतं। सः अचिन्तयत्, सर्वेषु अपि प्राणिषु स्थितः परमात्मा एव। यदि अहं पक्षिणः निवारयेयं तर्हि ते दुःखं प्राप्नुयुः। भगवता निर्मितम् अन्नं सुखेन खादन्तु नाम ते इति। अतः केषुचित् एव दिनेषु क्षेत्रस्थानि सस्यानि धान्यहीनानि जातानि। यत्किञ्चित् यत् अवशिष्टं तदपि कश्चित् ईर्ष्यालुः स्वस्य वृषभान् प्रेषयित्वा अनाशयत्। एतत् ज्ञातवान् क्षेत्रस्वामी तुकारामवर्यं बहुधा अनिन्दत्। सस्यानि लवित्वा कलं प्रति अनयत् च। तत्र यदा धान्यं निष्पादितं तदा महान् धान्यराशिः एव दृष्टः। प्रतिवर्षं यावत् प्राप्यते ततोपि 20 गुणितं धान्यं प्राप्तम् आसीत् तेन। मया अपराधः कृतः, अविवेकेन सज्जनः निन्दितः, दिक् माम् इति चिन्तयन् सः पश्चात्तापेन अश्रूणि श्रावितवान्। भगवता एव दत्ता अस्ति एषा धान्यसम्पत्तिः। अत्र तुकारामवर्यः एव कारणम्। अतः एतस्य अर्धभागः तुकारामवर्याय एव दातव्यः इति सङ्कल्प्य धान्यस्यूतान् शकटे आरोप्य कर्मकरद्वारा तुकारामवर्यस्य गृहं प्रति प्रेषितवान् क्षेत्रस्वामी। तुकारामः तस्मिन् समये देवपूजां कुर्वन् आसीत्। गृहाङ्गणे स्थिता तुकारामपत्नी आवली धान्यं समग्रं स्वगृहं प्रति एव आगतम् इति ज्ञात्वा नितरां सन्तुष्टा। आवली धान्यराशितः किञ्चित् धान्यं स्वीकृत्य पेषणाय उद्युक्ता। तुकारामस्य पुत्रः महादेवः धावन् गत्वा पितरम् अवदत्, अस्माकं गृहं धान्येन पूर्णम् इति। तावता तुकारामस्य पूजा समाप्ता आसीत्। अतः बहिः आगत्य सः धान्यराशिम् अपश्यत्। एतत् भगवता एव दत्तम् इति विचिन्त्य सः मध्यमार्गे स्थित्वा, भोः भोः जनाः आगच्छन्तु, यथेष्टं धान्यानि नयन्तु, धनं सत्पात्राय एव दातव्यम्, अन्नं तु सर्वेभ्यः इति उच्चैः अघोषयत्। जनाः अहमिकया आगत्य धान्यानि नीतवन्तः। अल्पे एव काले सर्वाः धान्यगोण्यः रिक्ताः। तदा कश्चन याचकः आगतवान्। एतत् दृष्ट्वा तुकारामः पत्न्या पेषण्याः पार्श्वे स्थापितानि धान्यानि एव आनीय दत्तवान्। तदा आवली अश्रूणि श्रावयन्ती पतिं च निन्दन्ती अवदत्, भाग्येन प्राप्तं धान्यमपि दत्तवान् भवान्, मम पुत्राः श्वः किं वा खादेयुः इति। तदा तुकारामः शान्ततया अवदत्, बुभुक्षा यथा अस्मान् बाधते तथा अन्यान् अपि बाधते। आत्मवत् सर्वभूतानि द्रष्टव्यानि। आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अस्मान् पोषयति भगवानेव इति। पत्युः एतत् उत्तरं श्रुत्वा आवली निरुत्तरा जाता।
एतस्य बोधनं सर्वथा अशक्यम् इति चिन्तयन्ती मौनेन स्थितवती सा।